ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಕಲಿಯುಗ ಕಾಮಧೇನು ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಈ ಗುರುವಾರ ನಾವು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯ ಕೃತ ರಾಘವೇಂದ್ರ ಕವಚ ಮಂತ್ರ. ಈ ಮಂತ್ರದ ಹೆಸರೇ ಹೇಳುವ ಹಾಗೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುದ್ರಿಂದ ಈ ಮಂತ್ರ ಕವಚದ ರೀತಿ ಭಕ್ತರನ್ನು ರಕ್ಷಿಸುತ್ತದೆ. ಭಕ್ತಿ ಮಾಡಲು ಮನಸ್ಸು ಬರ್ತದೆ, ಸಂಪತ್ತು ದೊರೆಯುತ್ತದೆ. ಇಲ್ಲಿ ಸಂಪತ್ತು ಅಂದ್ರೆ ಅಷ್ಟ ಐಶ್ವರ್ಯ, ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ, ದೀರ್ಘಾಯುಷ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಆರೋಗ್ಯ ಭಾಗ್ಯ ಲಭಿಸುತ್ತದೆ, ಕೀರ್ತಿ ದೊರೆಯುತ್ತದೆ, ಸಂತಾನಹೀನರಿಗೆ ಸಂತಾನ ಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಸಕಲ ಇಚ್ಛೆಗಳು ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಈಡೇರ್ತವೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ನಡೆದ ಒಂದು ಸತ್ಯ ಘಟನೆಯ ಬಗ್ಗೆ ತಿಳ್ಕೊಳ್ಳುವ. ಒಂದು ಪರಿವಾರದಲ್ಲಿ ಒಬ್ಬ ಬಾಲಕನ ಸಾವಾಗಿತ್ತು. ಆ ಬಾಲಕನ ತಂದೆ ತಾಯಿ ದುಃಖದಲ್ಲಿ ಮುಳುಗಿದ್ರು. ಆದರೂ ಅವರು ತಮ್ಮ ಮಗನನ್ನು ಗುರು ರಾಘವೇಂದ್ರರ ಬಳಿ ಕರ್ಕೊಂಡು ಹೋದ್ರು. ಗುರುಗಳು ಆ ಬಾಲಕನನ್ನು ನೋಡಿದ್ರು ಮತ್ತು ಅವರು ಶ್ರೀ ವಿಷ್ಣು ದೇವರಿಗೆ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಕಮಂಡಲದಿಂದ ದಿವ್ಯ ಜಲವನ್ನು ತೆಗೆದುಕೊಂಡು ಆ ಬಾಲಕನ ಮೇಲೆ ಹಾಕಿದ್ರು. ತಕ್ಷಣ ಆ ಬಾಲಕನಿಗೆ ಪ್ರಾಣ ಬಂತು ಮತ್ತು ಅವನು ಉಸಿರಾಡ್ಲಿಕ್ಕೆ ಶುರು ಮಾಡಿದ. ಕಲಿಯುಗ ಕಾಮಧೇನು ಅನ್ನುವ ಗುರುಗಳ ಹೆಸರು ಸುಳ್ಳಲ್ಲ ನೋಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಚಂದ್ರದೇವರು ಎಷ್ಟು ಬಾರಿ ಜನ್ಮ ಪಡೆದುಕೊಂಡಿದ್ದಾರೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ 3. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಜಿ.ಎನ್. ಶೆಟ್ಟಿ. ಜಿ.ಎನ್. ಶೆಟ್ಟಿ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಗುರು ರಾಘವೇಂದ್ರರ ತಾಯಿಯ ಹೆಸರೇನು? ಎ ಗೋಪಿಕಾಂಬಾ ತಾಯಿ, ಬಿ ಅನಲಾಂಬಾ ತಾಯಿ, ಸಿ ರಾಧಿಕಾಂಬಾ ತಾಯಿ, ಡಿ ರಾಸೇಶ್ವರಿ ತಾಯಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯ ಕೃತ ರಾಘವೇಂದ್ರ ಕವಚ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं। कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरं कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या। मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः। भक्त्या मुक्तिसुसम्पदं शुभप्रदं दीर्घायुरारोग्यकरम्। कीर्तिं पुत्रकळत्र बान्धवसुहृन्मूर्तिः प्रयाति ध्रुवम्। ॐ श्री सकलप्रदात्रे नमः।